गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। श्रीगुरुभ्यो नमः। वन्दे संस्कृतमातरं। सर्वेभ्यः नमस्काराः। शुभसायं च। योगन्धरायणः पद्मावत्याः हस्ते वासवदत्तां न्यासरूपेण निक्षिप्तवान् अथवा स्थापितवान्। एतेन कार्येण अर्धम् अवसितं भारस्य, तस्य भारः शिरोभारः इदानीम् अर्धं प्रायः समाप्तम्। यतः इदानीं वासवदत्ता पद्मावत्याः राजभवने सुरक्षिता अस्ति। न्यासस्य रक्षणं बहु सर्वथा करणीयम् इति शास्त्राणि वदन्ति। अतः तस्मिन् विषये सः विश्वस्तः। अनन्तरम् इदानीम् अग्रिम कार्यं किम् इति तस्मिन् विषये सः चिन्तयति। पद्मावती नरपतेर्महिषी भवित्री दृष्टा विपत्तिरथयैः प्रथमं प्रदिष्टा तत्प्रत्ययात् कृतमिदं न हि वाक्यान्युत्क्रम्य गच्छति विधिः सुपरीक्षितानि। पद्मावती नरपतेः महिषी भवित्री दृष्टा विपत्तिः अथ यैः प्रथमं प्रदिष्टा तत्प्रत्ययात् कृतम् इदं न हि सिद्धवाक्यानि उत्क्रम्य गच्छति विधिः सुपरीक्षितानि। प्रथमम् अन्वयं वदामि, अनन्तरम् अर्थमाङ्ग्लभाषया संस्कृतभाषया च। यैः प्रथमं नरपतेः विपत्तिः प्रदिष्टा, यैः प्रथमं नरपतेः विपत्तिः प्रदिष्टा अथ पद्मावती महिषी भवित्री दृष्टा इति दृष्टा इति शक्यते तत्र कर्तुम्। इति दृष्टा तत् प्रत्ययात् इदं कृतम् विधिः सुपरीक्षितानि सिद्धवाक्यानि उत्क्रम्य न गच्छति हि. Na and he, when he is followed by na, it emphasizes. Na is just not, na he means never. Tatha. इदानीं किम् अस्ति? सः वदति पद्मावती नरपतेः महिषी भवित्री दृष्टा विपत्तिरतयैः प्रथमं प्रदिष्टा। यैः प्रथमं नरपतेः विपत्तिः प्रदिष्टा. So he is telling, first let us go line by line. Padmavati narapatehe mahishi bhavitri. Padmavati will be wedded to the king. So it is predicted by the astrologers. And why can we trust that? Because Prathamam narapatehe vipattihi pradishta. The people who predicted the calamity for the king, that he is going to lose his kingdom and all that, that has already been proved. And now they have what next have they told? Padmavati narapatehe mahishi bhavitri. Padmavati is going to be our king's wife. Therefore, tat pratyayat, having trusted their words, idam kritam. Idam means I have pledged Vasavadatta. Idam means this work, what I have done just now. That means I have pledged, I have kept Vasavadatta as a Nyasa with Padmavati. And he justifies his action by telling Vidihi. That means the fate. Suparikshitani siddhavakyani utkramya nahi gacchati. Suparikshitani siddhavakyani. They are very well examined and proven true.
So suparikshitani siddhavakyani utkramya, having we cannot violate, even fate will not violate the words of these seers. प्रतिपदस्य अर्थं पश्यामः. यैः पुष्पकभद्र इति astrologer mean some 2-3 have told. यैः इत्युक्ते पुष्पकभद्रादिभिः प्रथमं पूर्वं नरपतेः विपत्तिः नरपतेः विपत्तिः इत्युक्ते शत्रोः आक्रमणं तथा राज्यात् बहिष्कृतः एषः उदयनः तत् प्रदिष्टा आदिष्टा. अथ अनन्तरं पद्मावती एषा मगधराजपुत्री पद्मावती नरपतेः महिषी. नरपते you can use it twice. नरपतेः our king Udayanas. महिषी she will be the queen. Bhavitri she is going to be. Iti drishta they have seen, they are the seers. Therefore those who have told already that the king will have some problem, the same people have told that Padmavati will be wedded to Narapati. यैः सिद्धपुरुषैः प्रथमम् उदयनस्य विपत्तिः तस्य जीवने कष्टकरकालः भवति इति उक्तं. तत् तथैव अभवत्, तत् सत्यम् अभवत्. इदानीं तैः किम् उक्तम् अनन्तरं पद्मावती उदयनस्य महिषी भविष्यति इति उक्तं. तेन आधारेण यत् मया दृष्टम्, एकं कार्यं तु दृष्टं सिद्धानाम्, अतः द्वितीयमपि करणीयम् इति कारणेन इदं तत् प्रत्ययात् इत्युक्ते तेषां वचने यः विश्वासः अस्ति तेन कारणेन इदं कृतम् इत्युक्ते वासवदत्तां पद्मावती समीपे न्यासरूपेण मया निक्षिप्ता, सा निक्षिप्ता. सुपरीक्षितानि सिद्धवाक्यानि, तस्य कारणं वदति. सुपरीक्षितानि सिद्धवाक्यानि, सिद्धानां वचनानि सर्वदा ते सर्वथा भविष्यति यद् भवति तत् सर्वं दृष्ट्वा एव वदन्ति. अतः सुपरीक्षितानि सिद्धवाक्यानि. उत्क्रम्य विधिः न हि गच्छति. उत्क्रम्य इत्युक्ते उल्लङ्घ्य, विधिः अपि तेषां वचांसि उत्क्रम्य उल्लङ्घ्य न गच्छति इति सः वदति. अत्र वसन्ततिलका छन्दः. So it is just Udayana telling, justifying his action. Second. And here after Yogandarayana, he is now assured and half his burden is eased. Then Bhasa has introduced entry of a brahmachari. ततः प्रविशति ब्रह्मचारी. तत्र कारणानि बहूनि सन्ति. एकं तु योगन्धरायणः मन्त्री अस्ति, काञ्चुकीयः अस्ति, अनन्तरं चेट्यः सन्ति, राजकुमारी पद्मावती अस्ति, उज्जयिनी सामान्य स्त्रीरूपेण वासवदत्ता अस्ति, तापसी अस्ति. इदानीं ब्रह्मचारी तत्र किं वेषवैविध्यं, किमपि भाषावैविध्यम् अपि भवति. एवं किञ्चित् तत्र पात्रवैविध्यम् अपि भवति. And Yogandarayana, not Yogandarayana, Bhasa, by introducing this character, he makes the audience, her spectators, known so many things. And one more thing, now as it is a stage setup, I'll just tell some a few things about the drama, as it is a drama. So in the center stage, that Tapasi, it is ashrama scene, where Tapasi is seated. Maybe earlier she was seated, she is standing, or whatever it is. Padmavati, Vasavadatta, Kanchukiya, Chetya, te sarve santi. So the brahmachari, from where should he enter the stage? For this purpose, on either side of the stage, a raised platform will be made. In YouTube, you can see a few Sanskrit dramas which have been enacted, like in the traditional style. So they are called as Mattavarani.
Mattavarani ityukte on both sides. This is the center stage. On just above, maybe a few inches above the center stage, on both the sides platforms will be made, will be erected. So the brahmachari, he can enter from the front amongst the audience, he can walk and enter, or from the side also he can enter. That is how this is made. So that he'll not be an intruder. Otherwise, how can he do this, isn't it? So that is how he enters. Pravishati brahmachari ऊर्ध्वम् अवलोक्य स्थितो मध्याह्नः. प्रायः सः ग्रीष्मकालः, इट वास् समर्. ऊर्ध्वम् अवलोक्य सः उपरि पश्यति. दृढमस्मि परिश्रान्तः, दृढम् अस्मि परिश्रान्तः, निश्चयेन अहम् अत्यन्त श्रान्तः. परिश्रान्तः इत्युक्ते टयर्ड्. यतः मध्याह्नः कालः. अतः कस्मिन् प्रदेशे विश्रमिष्ये? He has to enact that he is entering the ashrama, isn't it? So it's hot sun. You have to visualize these things. Scorching sun, अत्यंत ग्रीष्म, अत्यंत उष्ण कालः, आतपः अपि बहु अस्ति. अतः बसः प्रायः बहु दूरात् पादाभ्याम् आगत्य अत्यंत श्रान्तः अस्ति. इदानीं कुत्रचित् विश्रामं कर्तुम् इच्छति. अतः सः चिन्तयति, अथ कस्मिन् प्रदेशे विश्रमिष्ये? अहं कुत्र विश्रामं प्राप्नोमि? एवं परिक्रम्य एक विल गो राउंड. भवतु दृष्टं. उपायः दृष्टः इति चिन्तयति, इति आत्मानं वदति. अभितस्तपोवनेन भवितव्यम्. अभितः, probably अभितः is in front or maybe in few very short, in a few yards. तपोवनेन भवितव्यम्. There might be a तपोवन. अत्र समीपे एव. अभितः किञ्चित् गच्छामि चेत् तत्रैव तपोवनेन भवितव्यम्. प्रायः तत्र एकं तपोवनं निश्चयेन भविष्यति. तथा हि तस्य सः कारणं ऊहां करोति. किमर्थं यं प्रदेशं सः आगतवान् अस्ति तत् तपोवनम् इति बहु कारणैः सः एवमिति चिन्तयति. वेरी कीन् observation of the brahmachari. A beautiful description of the ashrama by Bhasa. So many things are here. The earlier this thing I told, it is Vasanta Tilak. Did I tell? Yes. Padmavati Narapater Mahishi Bhavit. These are just for people who are interested. Etattu Shardula Vikreditam. I think many of you now, you must be experts in making out the chandas. It is 19 letters. 19 have been, we have seen so many such verses. Visrabdham harinascharantya deshagata pratyaya vrikshah pushpa phalais samruddha vitapas sarve daya rakshitaha भूयिष्ठं कपिलानि गोकुलधनान्यक्षेत्रवत्योदिशो निस्सन्दिग्धमिदं तपोवनमयं धूमो हि बह्वाश्रयः. I'll read it again, then I'll split the sandhis. Visrabdham harinascharantya deshagata pratyayaha. Tatra sandhi lopaha. Vrikshah pushpa phalais samruddha vitapaha सर्वे दयारक्षिताः. भूयिष्ठं कपिलानि गोकुलधनान्यक्षेत्रवत्योदिशो निस्सन्दिग्धमिदं तपोवनमयं धूमो हि बह्वाश्रयः. प्रायः केचन किमिदं संस्कृतं नाम एतादृश कठिनपद्यं कथं पठामः तथा चिन्तयेयुः. The beauty lies in the compound words. That is the beauty of Samskrita, where you can coin many words and make it into one word. And what I suggest is, Prathamam yada patanti lekhanim va evam haste स्थापयित्वा एकैक अक्षरस्य अधोभागे मन्दं मन्दं पठन्तु. एकवारं पठन्तु, द्विवारं किञ्चित्
सन्धिच्छेदं कृत्वा ओहो अत्र काठिन्यं नास्ति इति तत्र स्वानुभवः. So Sanskrit's beauty is in the long words and precision more than anything. So many details can be in, like just like the medicine in the capsule. So many ideas can be put together in a verse, and that if you write a commentary for this, that can run a very long this thing for a long for a lengthy page. So atra tapovanasya varnanam asti. So he, by all these things, by observing all these things, he assumes that he has neared, he is approaching the Tapovana. Why? Here, the fawn or the deers are grazing unperturbed, feeling sure of their ground. The trees, all tenderly nurtured, have their branches laden with fruits and flowers. There also there are also the cows that are the wealth of the ashramas, they are in plenty, and nowhere a sign of soil that is tilled. The place is just as in like paddy, other things, they plow the ground. Nowhere such a scene is seen. Then again, the smoke that rises aloft from many places, undoubtedly they tell that it's a it's a hermitage. This is just roughly I'm telling. इदानीं संस्कृतभाषया यदा वदामि पुनः स्पष्टं भवति. विस्रब्धं हरिणाः, अत्र पदच्छेदं कृत्वा पठामि. विस्रब्धं हरिणाः चरन्ति, अचकिताः देशागतप्रत्ययाः, वृक्षाः पुष्पफलैः समृद्धविटपाः सर्वे दयारक्षिताः. भूयिष्ठं कपिलानि गोकुलधनानि अक्षेत्रवत्यो दिशः निस्सन्दिग्धम् इदं तपोवनम् अयं धूमः हि बह्वाश्रयः. अन्वयं वदामि. देशागतप्रत्ययाः हरिणाः अचकिताः विस्रब्धं चरन्ति. अत्र पश्यन्तु. इदानीं यदा एवं पदानि किञ्चित् चरन्ति इति क्रियापदेन सह योजयित्वा पठामि, तदा प्रायः सर्वेषाम् अर्थावगमनं बहु सुलभं भवति. अत्र तत्र कानिचन क्लिष्टपदानि भवेयुः. तत्र तस्य अर्थं तु अहं वदामि. देशागतप्रत्ययाः हरिणाः अचकिताः विस्रब्धं चरन्ति. Maybe roughly हरिणाः, you know. देशागतप्रत्ययाः, अस्तु, प्रथमम् अन्वयं वदामि अनन्तरं. सर्वे दयारक्षिताः वृक्षाः समृद्धविटपाः, पुष्पफलैः समृद्धविटपाः. सर्वे दयारक्षिताः वृक्षाः पुष्पफलैः समृद्धविटपाः. कपिलानि गोकुलधनानि भूयिष्ठम्. दिशः अक्षेत्रवत्यः. हि धूमः बह्वाश्रयः. इदं निस्सन्दिग्धम्, अतः निस्सन्दिग्धं तपोवनम् अस्ति इति that is understood. अस्तु, एकैकं पश्यामः. अत्र प्रथमं किं पश्यति सः? हरिणाः. हरिणाः किं कुर्वन्ति? चरन्ति. They graze, they eat grass. कथं चरन्ति? अचकिताः. They usually if they are in a place where people or other wild animals might come and attack them, usually they will be very, very scared and very alert.
बट् हियर् अचकिताः चरन्ति, ते निर्भयाः इति। अचकिताः इत्युक्ते यूजुवली देयर ऐबाल्स् विल् बि रोलिङ्ग् दिस् सैड् एण्ड् दट् सैड्, किन्तु अत्र कथं चरन्ति हरिणाः? अचकिताः, विस्रब्धम् इत्युक्ते अत्र निश्शङ्कं, तेषां किञ्चिदपि अन्य प्राणिः अन्यैः भयम् अस्ति इति किञ्चिदपि शङ्का नास्ति। देशागतप्रत्ययः इत्युक्ते प्रत्यय इत्युक्ते विश्वास। देशागतप्रत्ययः, दे आर् as if this देश इत्युक्ते प्रदेश, अत्र तावदेव they have that they are assured that desha agata pratyayah, the deers are assured that this place is very safe for them, therefore they are grazing without any fear. That's all. Harinaha deshagata pratyayah harinaha, because of the vishwasa that they have got that this place belongs to us. अचकिताः हरिण विस्रब्धं चरन्ति, किमपि भयं विना निर्भयेन निश्शङ्कं चरन्ति। अनन्तरं वृक्षाः कथं सन्ति? आश्रम इत्युक्ते वयं दृष्टवन्तः पूर्वमपि काव्येषु यदा पठामः, आश्रमे क्रूरं तत्र मतङ्गमहर्षेः आश्रमवर्णनं भवति रामायण महाकाव्ये। तत्र क्रूरप्राणिनः अपि वैरं विहाय परस्पर तत्र समरसभावना अस्ति, अतः आश्रम प्रदेशः इत्युक्ते तथैव। इदानीं भवन्तः शृङ्गगिरि प्रदेशस्य कथां माहात्म्यं यदा पठन्ति, तत्र एकः महान् सर्पः मण्डूकस्य गर्भिणी मण्डूक्याः रक्षणं कुर्वन् आसीत्। तद्दृष्ट्वा एव भगवत्पादाः अत्रत्य भूमिः अत्यन्तप्रशस्ता अस्ति इति प्रथमं तत्र शङ्करमठं स्थापितवन्तः इति कथा अस्ति। एवम् आश्रमः इत्युक्ते तत्र वैरं परस्पर एतादृश द्वेष तादृशभावनाः न भवन्ति। अत्र हरिणाः निर्भयेन चरन्ति प्रथमम्। अनन्तरं सर्वे दयारक्षिताः वृक्षाः। वृक्षाः कथं रक्षिताः? दयया रक्षिताः। तेषां जलसेचनमपि भवति, किन्तु अत्यन्तप्रीतिवात्सल्येन। दया इत्युक्ते आश्रमवृक्षाः। पुनः अत्र संस्कृतकाव्येषु परिसरविषये बहूनि पद्यानि, बहुविषयः भवति। तत्र शकुन्तला, अभिज्ञानशाकुन्तलविषये सा एकैकवृक्षं सस्यस्यापि जलसेचनं कृत्वा अनन्तरमेव स्वयं खादति स्म। एवं बहुषु, केवलं कालिदासस्य काव्ये इति न, बहुषु काव्येषु परिसरविषये अस्माकं पूर्वजानां प्रीतिः, तद्रक्षणे तेषां दायित्वं, जागरूकता इत्यादि विषयाः ज्ञायन्ते। अतः सर्वे दयारक्षिताः वृक्षाः। तत्रत्य वृक्षाः कथं सन्ति? दयया रक्षिताः, अत्यन्त प्रीत्या तत्रत्य जनैः रक्षिताः। ते कथं सन्ति? समृद्धविटपाः। तत्र शाखा, विटप इत्युक्ते शाखा, ब्राञ्चस्। समृद्धा, द ट्रीस् हाव् ग्रोन् वेरि बिग्, विशालवृक्षाः सन्ति। अनन्तरं पुष्पफलैः भरिताः। तत्र पुष्पाणि अपि सन्ति, फलानि अपि सन्ति। प्रायः ग्रीष्मकालः इति उक्तवती, सः ब्रह्मचारी आतपं दृष्ट्वा वदति, तदा सर्वत्र वृक्षेषु फलं पुष्पं भवति, अनन्तरं फलानि भवन्ति, एवम्। अतः सर्वे वृक्षाः ये तपस्वी जनैः रक्षिताः, अत्यन्तप्रीत्या पालिताः, ते पुष्पफलैः समृद्धाः। गोकुलधनानि, गोकुल गवामिव एतेषां तपस्विनां पूर्वम् आश्रमस्य धनम् इत्युक्ते गोधनमेव।
विश्वामित्र वसिष्ठकथायामपि वयं पठामः वसिष्ठः सुरभि इति धेनोः साहाय्येन अतिथिसत्कारं करोति इति। पूर्वं महाराजाः अपि ब्राह्मणेभ्यः गोदानं बहुधा कुर्वन्ति स्म। एवम् आश्रमस्य मूलधनम् एव गोधनम्। गावः कथं सन्ति? गोकुलधनानि कपिलानि भूयिष्ठम्। कपिला इत्युक्ते दट्स् ब्रीड् आफ् कौ यस्य अत्यन्त समृद्धिः अस्ति। Kapila is the color, usually that reddish brown color is Kapila. Kapilani Puishtam Gokuladhanani. So there are plenty of such cows. Bhuishtam ityukte Sankhayam santi. Dishaha ityukte tatra bhubhagaha. Dishaha is even direction. Tatratya bhubhagaha अक्षेत्रवत्यः तत्र किमपि कर्षणकार्यं they have not plowed the field. अक्षेत्रवत्यः क्षेत्रम् इत्युक्ते field अक्षेत्रवत्यः they have that means they are as it is, maybe grass is grown तथा अस्ति, they have not been cloned. अनन्तरं धूमः बह्वाश्रयः तत्र बह्वाश्रयः इत्युक्ते धूमस्य आश्रयः किं यज्ञ होम इत्यादीनि। धूमः तत्र यज्ञ यद्यपि मध्याह्नकालः तत्र कार्याणि कुर्वन्ति, त्रिविध अग्निहोत्रं कुर्वन्ति। ततः तत्र होमकुण्डेभ्यः धूमः उपरि आगच्छति। तद्दृष्ट्वा धूमः अपि बह्वाश्रयः तत्र नानाविधकार्याणि प्रचलन्ति, अतः धूमः अपि अस्ति। निस्सन्दिग्धम् एतेन कारणेन सः ब्रह्मचारी चिन्तयति निस्सन्दिग्धं निश्शङ्कम् अथवा निस्सन्देहम् इदं तपोवनम्। एतत् निश्चयेन तपोवनं स्यात्। मम अन्तः प्रवेशः सुलभ इति सः चिन्तयति। किमपि अयं त्यक्तवती। अयं धूमः बह्वाश्रयः हि। सो प्रथमपादे हरिणानां विषये अस्ति, कथं ते निर्भयाः चरन्ति। द्वितीयं तत्रत्य वृक्षसम्पत् कथमस्ति इति। तृतीयं गोसम्पत् कथमस्ति। अनन्तरं तत्रत्य भूभागः कथमस्ति इति। अनन्तरं तत्र धूमः दृश्यते। एतैः कारणैः निस्संशयेन इदम् आश्रमम् इति भाति इति सः आगच्छति। ब्यूटिफुल् डिस्क्रिप्शन्। यावत् प्रविशामि इदानीं सः आगच्छति, किञ्चित् अग्रे आगच्छति। तत्र सः प्रायः एषा पद्मावती आगतवती, रथेन आगतवती, रथिकाः भटाः ये आश्रमस्य अन्तः किमपि तेषां कार्यं नास्ति, अतः बहिः एव स्थितवन्तः। एवं बहुविध जनानि पश्यति। प्रविश्य अये तत्र अये इति भवितव्यम्। अये आश्रमविरुद्धः खलु एष जनः। सर्वाणि लक्षणानि आश्रम सदृशमेव अस्ति, किन्तु जनाः आश्रमे एतावन्तः जनाः न भवन्ति खलु इति सः चिन्तयति। आश्रमविरुद्धः खलु एष जनः। अत्र यान् पश्यामि ते आश्रमजनाः इति न दृश्यते। तत्र प्रायः सः काञ्चुकीयं पश्यति, अनन्तरं यौगन्धरायणं पश्यति, चेट्यः सर्वे सन्ति। अन्यत् अवलोक्य पुनः अन्यत्र पश्यति, अथवा तपस्वी जनोऽपि अत्र तापसीं पश्यति। अन्ये केचन तपस्विनः तत्र इतस्ततः ते तत्र चलन्ति स्म, तान् पश्यति। तपस्विजनः अपि अत्र, ओहो तपस्विजनाः अपि सन्ति अत्र। निर्दोषम् उपसर्पणम्।
मम अन्तः प्रवेशः निर्दोषः दोषः किमपि न भवति दोषरहितः भवति उपसर्पणम् इत्युक्ते समीपगमनम् किञ्चित् गच्छति पद्मावतीं वासवदत्तां ताः पश्यति अये स्त्रीजनः अत्र कथं सः ब्रह्मचारी अत्र स्त्रियः अपि सन्ति इति सः किञ्चित् आश्चर्यं प्रकटयति तदा काञ्चुकीयः तं दृष्ट्वा स्वैरं स्वैरं प्रविशतु भवान् सर्वजनसाधारणम् आश्रमपदं नाम स्वैरं स्वच्छन्दं वितौट् एनी फियर् अत्र आगच्छतु किमपि यतः सर्वजनसाधारणम् आश्रमपदं नाम अत्र किमपि शङ्का अथवा भयं सङ्कोचः मास्तु यतः आश्रम इत्युक्ते सर्वजनसाधारणम् अत्र जाति मत वर्ण कस्यापि तथा प्रवेशः निषिद्धः इति नास्ति सर्वे आगन्तुं शक्नुवन्ति सर्वेषां स्वागतम् अस्ति अत्र तदा वासवदत्ता इति दीर्घं निश्वस्य जस्ट वन रिमार्क she says then Padmavati पश्यतु Padmavati how caring and how observant vigilant she is because once Yogandarayana has given the responsibility of looking after Vasavadatta now Padmavati is very very vigilant ammo parapurusha darshanam pariharati arya maybe she has covered her face till now she was a bit maybe half covered now she turns this side and covers her face परपुरुष दर्शनम परिहरति आर्या she is avoiding इदानीं ब्रह्मचारी एतावत् पर्यन्तं किम् अभवत् कञ्चुकीयं पूर्वमेव दृष्टवती योगन्धरायणः तस्याः भ्राता एव तापसी स्त्री अस्ति चेट्याः सन्ति सर्वे परिचिताः एव परिचितजनमध्ये अस्ति एतावत् पर्यन्तम् इदानीं कोऽपि परपुरुषः आगच्छति अतः सा संकोचेन भयेन एवं पुनः मुखम् एवं तस्याः एवं अवगुण्ठनेन आच्छादयति अतः तद्दृष्ट्वा पद्मावती वदति परपुरुषदर्शनं परिहरति आर्या पूज्या दिस् नोबल लेडी परपुरुष शी अवॉइड्स सीइंग अदर मेन भवतु सुपरिपालनीयः खलु मन्यासः मत् न्यासः मन्यासः इत्युक्ते अथवा मम न्यासः whatever my deposit you can't call it as deposit you can call nyasa only that Yogandarayana what that responsibility he has given me suparipalaniya I have to safeguard काञ्चुकीयः सः पुनः वदति भोः पूर्वं प्रविष्टाः स्मः सः प्रतिगृह्यताम् अतिथिसत्कारः किमर्थं काञ्चुकीयः वदति इत्युक्ते सः कारणं वदति पूर्वं प्रविष्टाः स्मः वयम् अत्र अस्मिन् तपोवने बहु पूर्वमेव आगताः वयं प्रतिगृह्यताम् अतिथिसत्कारः संकोचः मास्तु वयं कारणान्तरेण अत्र प्रविष्टाः भवान् अन्तः आगच्छतु सत्कारं स्वीकरोतु अत्र अतिथिसत्कारः इति अस्ति so on the stage there are no props usually संस्कृत नाटकेषु एतत् सर्वं न भवति otherwise nobody can move around in the stage अतः यत्र यत्र अधिक विवरणम् आवश्यकम् इदानीम् अतिथिसत्कारः सर्वं मुद्राद्वारा सर्वं क्रियते सः जलं पिबति एवं त्रिपताकाः भिन्न भिन्न मुद्राः सन्ति using that they drink water fire all these in Bhasa's Nataka we see some violations but still even here we don't see much this thing so drinking the water or doing the fire agnihotra or it can be some eating and that, all these things cannot be shown only through mudras they will do that achamya sah tad etad आचमनं कृत्वा भवतु निवृत्तपरिश्रमोऽस्मि यदा द्विवारं भवति द्विरुक्तिः तत्र इतोपि दृढीकर्तुं तद् भवति just to emphasize that yes I am really relieved निवृत्तपरिश्रमोऽस्मि
मम परिश्रमः अपगतः, मम श्रान्तिः अपगता। योगन्धरायण भोः कुत आगम्यते, क्व गन्तव्यं, क्वाधिष्ठानमार्यस्य। योगन्धरायणस्य तस्य विषये महान् कुतूहलः अस्ति। तं दृष्ट्वा सी द phrases, कुत आगम्यते, कुतः आगम्यते, क्व गन्तव्यं, क्व अधिष्ठानमार्यस्य. This is a very शिष्टाचारपूर्ण भाषा. Instead of asking putra bhavan bhavatah नाम किं, भवान् कुत्रत्यः, instead of directly asking kuta agamyate, from where are you coming, क्व गन्तव्यं, कुत्र गन्तव्यं भवता, क्व अधिष्ठानम् आर्यस्य. आर्य इत्युक्ते पुनः पूज्य इति, अधिष्ठानम् इत्युक्ते वास, कस्मात् स्वग्रामः, प्रदेशः कः इति प्रश्नत्रयं पृच्छति. तदा तस्य एका कथा एव अस्ति ब्रह्मचारिणः. भोः श्रूयताम्, राजगृहतो अस्मि. राजगृह इस् द प्लेस् हियर्, नाट् राजभवन, राजगिर्, यत् द capital of Udayana. I told Kaushambi was the earlier capital, Rajagriha. Bhoho Shruyatam, Rajagrihatah asmi. I am from Rajagriha. Aham Rajagrihatah agachan asmi. Shruti Visheshanartham Vatsabhumau Lavanakam Nama Gramaha. Just for your information, Shruti Visheshartham ityukte अत्र भवान् पृष्टवान् खलु, अतः श्रूयतां. तत्र अस्तु, तत्र विशेष कारणं वक्तव्यम् इत्युक्ते प्रदेशः, मुख्यप्रदेशः तु राजगृहः. तत्रापि वत्सभूमौ, वत्सदेशे लावाणकं नाम ग्रामः. इदानीं प्रथमं राज्यम् उक्त्वा अनन्तरं ताल्लोक, तथा तत् प्रदेशं तत्र वदन्ति खलु, तथा सः सर्वं श्रुतिविशेषणार्थं वत्सभूमौ लावाणकं नाम ग्रामः. मम ग्रामः राजगृहे लावाणकं नाम ग्राम. तत्रोषितवान् अस्मि, तत्र उषितवान् अस्मि, तत्र अहं वासं कृतवासः अथवा वासं कृतवान् अस्मि. मम ग्रामः, सामान्य भाषया मम ग्रामः लावाणकः राजगृह इति राज्ये अस्ति, तत्र अहं वासं कृतवान्. लावाणकस्य नाम श्रुत्वा वासवदत्तायाः दुःखं द्विगुणितं भवति. आत्मगतं सा वदति, हा, लावाणकं नाम लावाणकसङ्कीर्तनेन पुनर्नवीकृत इव मे सन्तापः. She repeats that name to herself. मनसि सा न वदति, स्वगतम् इति आत्मगतं. लावाणकं नाम, एषः ब्रह्मचारी मम प्रिय उदयनः यत्र अस्ति लावाणकग्रामे ततः आगच्छति किम्? लावाणकसङ्कीर्तनेन, जस्ट् बै अटरिङ्ग् दट् वर्ड्, लावाणक इति नाम स्मरणेन पुनः नवीकृत इव मे सन्तापः. मे सन्तापः, मम दुःखं पुनः नवीकृत इव. पूर्वं यद्यत् प्रवृत्तं उत्तमं दुःखं सुखं द्वावपि. She has enjoyed the royal life. Tatra Lavanaka, actually Lavanaka was a small province in Vatsadesha where Udayana was he was attacked by Aruni, his cousin, and he moved to this smaller place called Lavanaka. But still Vasavadatta lived there happily with Udayana for some time. अतः लावाणक नाम श्रुत्वा तस्याः मनसि विविध भावनाः आगच्छन्ति. तत्र सन्तापः अधिक, अहं प्रियेण विरहिता अस्मि, सः कथं स्यात्, किं कुर्यात् मां विना, एवं बहुविधभावनाः तस्याः मनसि भवन्ति. योगन्धरायणः सः जानाति, एषा एवमेव पुनः किमपि बहु रोदिति, अनन्तरं पद्मावत्याः संशयः आगच्छति, एवं सर्वं भवति खलु.
अतः सः बहु चतुरः। सः विषयान्तरं पृच्छति। अथ परिसमाप्ता विद्या, एषः उक्तवान् खलु अहं तत्र लावणकग्रामे वसामि इति। अथ परिसमाप्ता विद्या, भवतः विद्याभ्यासः परिसमाप्ता, समाप्तं किम्? विद्याभ्यासः समाप्तः किम्? न खलु तावत्, न इति वदति, नो इण्डीड् इति। यद्यनवसिता विद्या किम् आगमनप्रयोजनं? सर्वं योगन्धरायणः एव पृच्छति। यदि अनवसिता विद्या, यदि अत्र सन्धिः अस्ति, यदि अनवसिता विद्या, यदि विद्याभ्यासः न समाप्तः, किम् आगमनप्रयोजनं? किमर्थम् अत्र आगतवान् अस्ति? ब्रह्मचारी वदति, तत्र खल्वतिदारुणं व्यसनं संवृत्तम्। तत्र इत्युक्ते लावाणकग्रामे खलु अतिदारुणं व्यसनं, खलु अत्र सन्धिः अस्ति, तत्र खलु अतिदारुणं व्यसनं संवृत्तम्। सः वदति लावाणक इति ग्रामे अतिदारुणम् अत्यन्त भीषणं व्यसनं, विपत्तिः संवृत्ता, तत्र महान् दुरन्तः जातः, ग्रेट् ट्राजेडी happened there इति वदति योगन्धरायण। कथमेव इत्युक्ते कथम् इत्येव, हौ इस् दट् एवं पृच्छति। तदा ब्रह्मचारी वदति, तत्रोदयनो नाम राजा प्रतिवसति, तत्र उदयनो नाम राजा प्रतिवसति। तत्र लावाणकग्रामे एकः महाराजः अस्ति, तस्य नाम उदयनः इति। सः स्वस्य तद् किम् अभवत्, किमर्थं विद्याभ्यासः असमाप्तः तथापि आश्रमम् आगतवान् इति यदा योगन्धरायणः पृच्छति, तस्य उत्तरम् क्रमेण एवं वदति। तत् श्रुत्वा योगन्धरायणः, श्रूयते तत्र भवान् उदयनः, किं सः? Yes, I have heard that there is a king called Udayana. So what? Very naturally सः अत्यन्त स्वाभाविक शैल्या पृच्छति। श्रूयते, सर्वे जानन्ति, वत्सदेशः लावाणकग्रामः, तत्र उदयनः इति महाराजः अस्ति, सः अत्यन्त कलाप्रेमी, ललित धीरललितः, दक्षः, सर्वं श्रूयते। भवति उदयनः, किं सः? किं सः इति अगेन् इट्स् see कः सः न, किं सः, that means it means together, so what? Yes, he is there. That means how are you related with that incident? Udayana is there, you are a student, so what? इति। तस्यावन्ती राजपुत्री वासवदत्ता नाम पत्नी दृढम् अभिप्रेता किल, दृढम् अत्र क्षम्यतां, तत् समीकरणं करोमि, तत्र दोषः अस्ति, कदाचित् एवं भवति, पठामि तथापि दोषः पाठनसमये एव ज्ञायते। तत्र तस्य इत्युक्ते कस्य? उदयनस्य अवन्ती राजपुत्री, अवन्तीदेशस्य राजकुमारी, वासवदत्ता नाम पत्नी, वासवदत्ता नाम पत्नी, तस्य अत्यन्तप्रिया, दृढम् अभिप्रेता, सा अत्यन्तप्रीतिपात्रा वासवदत्ता नाम पत्नी अस्ति। अभिप्रेता इत्युक्ते अत्यन्तप्रिया। अवन्तीदेशे किम् अभवत् इति भवितव्यम्, maybe he has a wife called Vasavadatta, ततस्ततः and then bhavitavyam, again this irbeku, maybe perhaps she is there, she is his wife, ततस्ततः then ततस्मिन् मृगया निष्क्रान्ते राजनि ग्रामदाहेन सा दग्धा, ततः अनन्तरं तस्मिन् मृगया निष्क्रान्ते, तस्मिन् इत्युक्ते महाराजः उदयनः मृगया निष्क्रान्ते, सः यदा मृगयायाम् आसक्तः, मृगयार्थं वनं गतवान्, as he went for hunting, that is sati saptami prayoga, grammatical speciality. As the king had gone for hunting,
तथा भवति। मृगया निष्क्रान्ते राजनि ग्रामदाहेन सा दग्धा। तत्र लावाणकग्रामस्य अग्निदुरन्तः जातः। तस्मिन् अग्नौ सा दग्धा। सा इत्युक्ते वासवदत्ता दग्धा, अग्निवशा जाता। अस्तु, ततस्ततः एषः पुनः पृच्छति, अस्तु, न तत्र वासवदत्ता तद् श्रुत्वा आत्मगतम्, अलीकम् अलीकं खलु एतत्। अलीकम् इत्युक्ते असत्यम् असत्यम्। तस्याः मनसि अहं जीविता अस्मि, जीवामि मन्दभागा, अहं जीविता एव अस्मि, तथापि एषः एवं वदति, अलीकम् अलीकं। सः श्रोतुमपि न इच्छति। कथं मम विषये अहं यदा जीविता अत्रैव साक्षात् स्थितवती, एषः एवं वासवदत्ता ग्रामदाहेन दग्धा इति वदति इति सा तस्याः मनसि बहु दुःखम् अस्ति, अतः एवं वदति। योगेन्दरायणः पुनः अग्रे श्रोतुम् इच्छति। ततस्ततः यतः ब्रह्मचारी किमर्थम् अत्र आगतवान् इति ज्ञातव्यं खलु। उदयनः अस्ति, लावाणकग्रामः अस्ति, अवन्तीराजपुत्री अस्ति, सम्बन्धः कः ब्रह्मचारी अत्र आगन्तुम्। अतः पुनः पुनः ततस्ततः एण्ड् देन् एवं पृच्छति। ततस्ताम् अभ्यवपत्तु कामो योगन्धरायणो नाम सचिवस्तस्मिन्नेवाग्नौ पतितः। ततः एण्ड् देन् ताम् अभ्यवपत्तु कामः। दोषः अस्ति वा इति पश्यन्ति अस्मि। तत्र तस्मिन् अग्नौ अभ्यवपत्तु कामः, तां वासवदत्तां रक्षितुम् इच्छन् योगन्धरायणो नाम सचिवः, योगन्धरायण इति तस्य मन्त्रिणः नाम, सचिवः मन्त्री, तस्मिन्नेव अग्नौ पतितः। यस्मिन् अग्नौ वासवदत्ता पतिता, दग्धा, she was burnt to ashes, तां रक्षितुं योगन्धरायणः गतवान्। अभ्यवपत्तु कामः, रक्षितुं सन्त्रासकामः, सः अपि तत्र गतवान्, किन्तु सः अपि अग्नौ पतित्वा सः अपि भस्मीभूतः। सचिवः तस्मिन्नेव अग्नौ पतितः। सत्यं पतित इति ततस्ततः ओ सः सत्यम् इत्युक्ते is it true that he also he went into the fire to safeguard her or to save her, and he was also burnt to ashes. That means, is it true that he is dead? ततस्ततः पश्यतु, यद्यपि योगन्धरायण and between योगन्धरायण and वासवदत्ता, योगन्धरायण so stable, सः स्थिरचित्तः मन्त्री सः, यतः तस्य लक्ष्यम् अन्यदस्ति। इदानीं भावविकारं न प्रदर्शयति। वासवदत्ता तु स्त्री, अनन्तरं सा पत्या वियुक्ता अस्ति, विरह भावनया कातरा अस्ति। योगन्धरायणः तदा किञ्चिदपि तादृशीं भावनां न प्रदर्शयति। सत्यं पतित इति, पतितः इति पदं तत्र। ततस्ततः ब्रह्मचारी। ततः प्रतिनिवृत्तो राजा तद्वृत्तान्तं श्रुत्वा तयोः वियोगजनितसन्तापस्तस्मिन्नेवाग्नौ प्राणान् परित्यक्तु कामो अमात्यैर्महता यत्नेन वारितः। यद्यपि वाक्यं दीर्घमस्ति, क्लेशः नास्ति। इदानीं मन्दं मन्दं तत्र सन्धि पदच्छेदं कृत्वा पठामि। ततः प्रतिनिवृत्तः राजा तत् वृत्तान्तं श्रुत्वा तयोः वियोगजनितसन्तापः एकपदम्, अत्र यु केनाट् कट् दिस् वर्ड्। तस्मिन् एव अग्नौ प्राणान् परित्यक्तु कामः अमात्यैः महता यत्नेन वारितः। तदा किम् अभवत् उदयनस्य? का गतिः इत्युक्ते, प्रतिनिवृत्तः राजा, सः मृगयार्थं गतवान् आसीत्, मृगयां समाप्य पुनः लावाणकग्रामम् आगतवान् राजा। तद्वृत्तान्तं श्रुत्वा, वृत्तान्त इत्युक्ते अत्र यत्र अग्निदुरन्ते वासवदत्ता दग्धा,
तां रक्षितुं योगन्धरायणः मन्त्री अपि अग्निं प्रविष्टवान् सः अपि तस्मिन्नेव अग्नौ दग्धः भस्मीभूतः एवं वृत्तान्तम् इत्युक्ते वार्तां श्रुत्वा आकर्ण्य तयोः वियोगजनितसन्तापः तयोः द्विवचनं his loss was too much because he had lost his very beloved wife as well as his very dear minister. तयोः वियोगजनितसन्तापः उदयनस्य मनसि महान् सन्तापः जातः वियोगेन तयोः वियोगेन अतः सः किं कृतवान् तस्मिन्नेव अग्नौ सः प्रायः तदा इतोपि अग्निः तत्र आसीत् सः अपि अहं जीवितुं न इच्छामि वासवदत्तां विना योगन्धरायणं विना अहं जीवितुं न इच्छामि मम जीवनस्य अर्थमेव नास्ति इति एवं प्रायः एवं भिन्नभिन्नरीत्या प्रलपन् सः तत्रैव अग्नौ प्राणान् परित्यक्तुकामः सः जीवितुं न ऐच्छत् अतः प्राण परित्यक्तुकामः he was ready to sacrifice himself falling into the fire plunging into the fire then किम् अभवत् अमात्यैः महता यत्नेन वारितः रुमण्वान् अन्ये अमात्याः आसन् खलु तत्र with great difficulty महता यत्नेन वारितः he was stopped from jumping into the fire अत्र स्थगयामः अस्तु प्रश्नाः किमपि अस्ति वा पूर्णिमा have allowed you to speak. नमो नमः महोदये. नमो नमः. अक्षेत्रवत्याः अक्षेत्रवत्यः क्षेत्र is a field where you grow paddy other crops. क्षेत्रवती इत्युक्ते the field that is plowed. Usually they do all that before plowing before sowing the seeds. That is called they cultivate the land. So uncultivated land. That means maybe the weeds were there or some parts were as it is. Nowhere he could see that there was so no the trace. land was as it is. As it is. उपसर्पणम् उपसर्पणं समीपगमनं. समीपं उपसृत्य having approached. उपसर्पणम् इत्युक्ते सः वदति ओ एतत् तपोवनम् अहं गच्छामि समीपं गच्छामि इति. परिहरति आर्या. परिहरति is just to you solve this. कुत्र आसीत् खलु तद् अत्र परपुरुषदर्शनं परिहरति इति खलु. पद्मावती वासवदत्ता she avoids seeing other men. गीर्वाणी. धन्यवादः. एतत्तु स्वप्नवासवदत्तविषये नास्ति. मालविकाग्निमित्रं भवत्याः बोधितम् इति अहं श्रुतवती. वयं श्रोतुं शक्नुमः वा? शक्नुवन्ति. तत्र कोर्सस् मध्ये गच्छतु. तत्र कोर्स् मालविकाग्निमित्रम् इति नुदतु. type in then you will get. Maybe for every course you have to enroll and only then you are allowed to watch the videos or तथा अस्ति प्रायः. तथा करोतु. मालिनी. धन्यवादः. मालिनी इति अस्ति वा? अस्मि मैम. नमस्ते. नमस्ते नमस्ते मैम. आश्रमस्य वर्णने यदा करोति न ब्रह्मचारी तदा एक शब्द आसीत् भूयिष्ठ इति. भूयिष्ठ इस् इन् प्लेन्टि. ओके. भूयांसि भूयिष्ठं तत् सर्वं भूयिष्ठ इस् सूपर्लेटिव् लैक् ज्येष्ठ कनिष्ठ भूयिष्ठ इट्स् अबण्डेण्ट्. मूलशब्द किं भवति? मूलशब्द किं भवति? भूयान् भूयांसि तथा भवति. अस्तु. कोऽपि नास्ति. एषः महोदयः
रमा वा राम वा न जाने। महोदय बह्वाश्रयः इत्युक्ते किम्? एकः प्रश्नः, राममहादेवन् वा अथवा तत्र नाम किम्? राम महादेव राम श्रीरामः न ओहो राम तथा। महादेवन् हा, राम महादेवन् यतः आङ्ग्लभाषया यदा लिखामः न ज्ञायते अतः। रमा नास्ति पृच्छतु राम। महोदय। हा, हा, अस्तु, ज्ञातम्। बह्वाश्रयः इत्युक्ते किं महोदय? तत्र होमद्रव्याणि भवन्ति खलु। बह्वाश्रयः, धूमः बह्वाश्रयः इति अस्ति। तत्र विविध अग्निहोत्रकार्याणि, आहवनीय, गार्हपत्य, दाक्षिणायन, एवं भिन्न भिन्न कार्याणि भिन्न भिन्न स्थलेषु भिन्न भिन्न समयेषु भवन्ति खलु। अनन्तरं प्रातरारभ्य रात्रिपर्यन्तम् एवं होम हवन यज्ञादीनि भवन्ति तत्र आश्रमे। अतः बह्वाश्रयः धूमः इत्युक्ते विविध होमकार्याणि कार्यैः धूमः इति बह्वाश्रयः धूमः। The fire that is coming out, or the smoke that is coming out, is because of many such sacrificial sacrifices, yajnas. आश्रयः इत्युक्ते आश्रमकार्याणि वा? न बह्वाश्रयः इत्युक्ते the sources are many for this dhumam, that is the meaning. That means it is, see, for example, if it were to be a grihastha's house, usually for cooking, maybe half, first part of the day you can see smoke, isn't it? Earlier we had this fireplace and all that. But in ashrama, the whole day, different types of rituals are being done. So because of that, dhumah api idanim madhyanakalः यदा ब्रह्मचारी प्रविशति, अतः सः चिन्तयति, ओहो निश्चयेन एषः आश्रमः अथवा एतत् तपोवनं, यतः धूमः मध्याह्नकाले अपि अस्ति, प्रायः विविधकार्याणि अत्र होमकार्याणि भवन्ति, तस्मात् धूमः इति सः चिन्तयति। अस्तु, पुनरेकः प्रश्नः। पद्मावती नरपतेः इति महिषी भवित्री। पद्मावती नरपतेः महिषी भवित्री दृष्टा विपत्तिः इत्यस्ति। One drishta and pradishta is there in that. Drishta, one is pradishta is they have foretold this Pushpakabhadra. Drishta narapatehe महिषी भवित्री iti drishta. They have seen they are foresighted people. So they have seen they have seen Padmavati as wedded to Udayana, that she will be becoming Udayana's wife. धन्यवादः। अस्तु, स्थगयामः अत्र। क्वेश्चन् आन्सर्स्। भगिनी, पुस्तकविषये अहं तत्र सेण्ड् द लिङ्क् भगिनी, अतः कृपया तत्र एकवारं पश्यतु। अस्तु, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादाः, शुभरात्रिः। अग्रिम सोमवासरे 6:30 पुनर्मिलामः।